ओम पवमानस्सु वर्जनः पवित्रेण विचर्षणिः यः पोता स पुनातु मा पुनन्तु मा देव जनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवद् पवित्रेण पुनाहिम शुक्रेण देवदीद्यत् अग्ने क्रत्वा क्रतु गुम्रनु यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वी स्तनुवो वीतपृष्ठाः तया मदन्तस्य धमाद्येषु वयग्गुस्यामपदयोरयीणां वैश्वानरो रश्मिभिर्मा पुनादु वातः प्राणेने शिरोमयो भूः द्यावा पृथिवी पयसापयोभिः ऋतावरी यज्ञये मा पुनीतां बृहद्भिः सवितस्त्रुभिः परिशिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहिम येन देवा अपुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मण इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषभिः संहृतगुं रसं सर्वगुं सपूतमश्नाति स्वदितं मातरिष्वन पावमानीर्यो अध्येति ऋषभिः संहृतगुं रसं तस्मै सरस्वती दुहे क्षीरगुं सर्पिर्मधुदकं पावमानी स्वस्त्ययनीः सुदुघा हि पयस्वतीः ऋषभिः संहृतो रसः ब्राह्मणेष्वमृतगुं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघा हि घृतश्च्युतः ऋषभिः संहृतो रसः ब्राह्मणेष्वमृतगुं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगुं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीत्या यमो राजा प्रमृणाभिः पुनातु मा जातवेदा मूर्जयन्त्या पुनातु भूर्भुवस्वः तच्छञ्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जगातुभेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 ॐ